नमो भर्त्याय च भर्त्याय च नमो भात्याय च रेक्ष्म्याय च नमो भास्व्याय च भास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो देवदाय च भूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शिव्याय च फेन्याय च नमः शीतलाय च प्रभात्याय च नमः किंकुंशिलाय च चरणाय च नमः कपमने च कुंडले च नमः हिरण्याय च प्रबुद्ध्याय च नमो विजयाय च गोष्ठ्याय च नमः स्थल्याय च केशाय च नमो हृदयाय च निवेद्याय च